श्रीदत्तोत्रेयस्तोत्र जटाधरं पाण्डुरङ्गं शूलहस्तं कृपाणिं सर्वरोगहरे देव दत्तात्रेयं भजे अस्य भगवान भगवान् नारदऋषिः अनुष्टुं छन्दः श्रीदत्तपरमात्मा देवता श्रीदत्तप्रीत्यर्थे जपे विनियोग जगदुत्पत्तिकर्ते च स्थितिसंहार हेतवे भोपाशविमुक्ताय दत्तत्रेय नमस्तु ते जराजन्मविनाशाय देहशुद्धीकराय मूर्ति दत्तत्रेय नमस्तुते कर्पूरकान्तिदेहाय ब्रह्ममूर्तिधराय च वेदशास्त्रपरिज्ञाय दत्त्रे नमस्तुते रस्वदीर्घकृशस्थूल नामगोत्रविवर्जित पञ्चभूतैकदीप्ताय दत्त्रेय नमस्तुति यज्ञभोक्ते च यज्ञाय यज्ञरूपधराय याद्न्या च यज्ञप्रियाय सिद्धाय दत्तोत्रेय नमस्तुते आदौ मध्यविष्णुरत्ने देवः सदाशिव मूर्तित्रयस्वरूपाय दत्तोत्रेय नमस्तुते भोगालयाय भोगाय योगयोगाय धारिणी जितेन्द्रियजितज्ञाय दत्तोत्रेय नमस्तुते दिगम्बराय दिव्याय दिव्यरूपधराय च सदोदितपरब्रह्म दत्तोत्रेय नमस्तुते जम् द्वीपमहाक्षेत्रमातापुरनिवासिनी जयमानसता दत्तत्रेय नमस्तुते भिक्षाटनं गृहे गृहामयि पातरं हे मयं करे नानास्वादमयि भिक्षा दत्तत्रेय नमस्तुते। ब्रह्मज्ञानमयी मुद्रा वस्त्री चाकाशभूतले प्रज्ञानघनबोधाय दत्तोत्रेय नमस्तुते औधूतसदनानन्दपरब्रह्मस्वरूपिणी विदेहदेहरूपाय दत्तोत्रेय नमस्तुते सत्यरूप सदाचार परोक्षाय दत्तत्रेय दत्तोत्रेय नमस्तुति शूलहस्तगदापाणि वनमाला सुकन्धर यज्ञसूत्रधर ब्रह्माण् दत्तोत्रेय नमस्तुतिः क्षराक्षरस्वरूपाय परात्पराय च दत्तमुक्तिपरस्तोत्र दत्तोत्रे अणमस्तुति दत्तविद्यानलक्ष्मीश दत्त स्वात्मस्वरूपिनि गुणनिर्गुणरूपाय दत्तोत्रे अणमस्तुति शत्रुनाशकरं स्तोत्रं ज्ञानविज्ञाना सर्वपापशं याति दत्तात्रेयं नमस्तु ते दत्तस्तोत्रं महादिव्यं दत्तप्रत्यक्षकारकं दत्तात्रेयप्रसादाच्च नारदं पुरकीर्तितम् इति श्रीनरदपुराणे नारदविरचितं दत्तात्रेयस्तोत्रं सम्पूर्णम्